सार्धषड्वादनम् अभवत्। वयं प्रारम्भं कुर्मः। नमस्काराः। प्रप्रथमतया एकं दोषनिवारणं मया करणीयम्। आपणी इति बहुधा मया उक्तम्। आपणी इति न शाप्, आपणः भवत्या उक्तं स्यात्। अहमपि चिन्तितवान् किमर्थम् एतादृशम् उक्तवान् इति। आपणी इति मया उक्तं, तत् असमीचीनम्। आपणः अकारान्त पुल्लिङ्गः सुलभाय भवति। आपणः आपणी न, तत् मम मनसि स्फुरितम् अभवत्। अस्तु, ह्यः वयं भूतकालप्रयोगस्य गतवान्, गतवती, गतवन्तः, गतवत्यः इति वयं दृष्टवान्। भवान् शब्दवत्, भवान् तस्य बहुवचनं भवन्तः, भवती तस्य बहुवचनं भवत्यः। तादृशमेव अत्रापि गतवान्, गतवन्तः, गतवती, गतवत्यः। स्त्रीलिङ्गं भवति चेत् गतवती, गतवत्यः। पुल्लिङ्गः भवति चेत् गतवान्, गतवन्तः। वयं तत् चतुर्थपङ्क्तिं दृष्ट्वा किञ्चित् वाक्यं वदामः। पूर्वं पञ्चवाक्यानि लिखितवन्तः स्यात्। भवती दिनद्वयं न आगतवती, पञ्चवाक्यं वदतु, पनिष्मेण्ट्। पञ्चवाक्यानि वदतु, नो चेत् मीनाक्षी साहाय्यं करोति। पञ्चवाक्यानि वदतु। पुरातन भवतु, पञ्चवाक्यानि वदतु, अनन्तरं पश्यामः कियत् पुरातनम् अभवत् इति। काशीनगरे एकः पण्डितः वसति। यत्र कुत्रापि न आनीतवती एतत् वाक्यं। किमर्थम् इत्युक्ते नगरे इति ह्यः एव अभवत्, सप्तमी विभक्ति। भवतु, काशीनगरे सप्तमी विभक्ति। काशीनगरे एकोऽपि पण्डितः आसीत्। पण्डितस्य समीपे एकः शिष्यः आगच्छति। एकः संस्कृतं पठवान्। शिष्यः वदति, आचार्यः विद्याभ्यासम् अहम् आगतः, अभ्यासार्थम् आगतः, अभ्यासार्थम् आगतः। भवतु, भवान् वदतु वाक्यानि किमपि लिखितवन्तः। प्रातःकाले द्विचक्रवाहनानि आगतवान्। द्विचक्रिकवाहनेन आगतवान्। भवतु भवतु, तृतीयविभक्ति अस्माभिः उत्तमं वाक्यमेव। भवान् किमपि वदति, एकं वाक्यं वदतु भोः। ह्यः रात्रौ किं खादितवान् इति वदतु। ह्यः रात्रौ, पश्यन्तु, रात्रि शब्दस्य सप्तमी रात्रौ इति भवति। ह्यः रात्रौ, इन् द नैट्, रोटी खादितवान्। अस्तु, वाक्यानि लिखितवती, उच्चैः पठतु। प्रकोष्ठे त्रीणि वातायनानि सन्ति। उत्तमम्। वातायनाः त्रयः, वातायनम् एव, वातायनानि सत्यं। मम माता मह्यम् अतीव प्रियमस्ति। मयि, मह्यं न, मयि अतीव प्रियमस्ति। प्रदर्शयति। ह्यः भवती
जन्मदिवसः पूर्णमासे गतमासे भवती जन्मदिवसः अभवत् भवत्याः जन्मदिवसः अभवत् भवती न भवती इस् यू भवत्याः जन्मदिवसः अभवत् अहं दिने विविधानि उपहाराः यच्छामि अस्मिन् दिने ऑन दैट डे एवं वक्तुम् इच्छति किल दिने इति सप्तमी अस्ति तस्मात् अस्मिन् दिने विविधानि उपहाराः यच्छामि हा भवतु उत्तमम् अस्तु वयं चतुर्थपङ्क्तिं दृष्ट्वा किञ्चित् वाक्यस्य अभ्यासं कुर्मः ततः आरभ्य गिरीश फोर्थ कॉलम चतुर्थपङ्क्तिं गतवान् एकं वाक्यं वदतु गतवान् पास्ट टेन्स गतवान् I went किमपि वाक्यं वदतु अहं ह्यः कदा गतवान् ह्यः रात्रौ गृहं गतवान् गृहं गतवान् भवतु वार्तापत्रिकां पठितवान् उत्तमम् अद्य प्रातःकाले किञ्चित् समयः अहं वार्तापत्रिकां पठितवान् भवतु अनन्तरं पतितवती अहं भवती स्त्रीलिङ्गम् इति कारणेन पतितवती भवतु अहम् अद्य प्रातःकाले ऐश्वर्यया सह क्रीडितवती तृतीया विभक्ति अस्माभिः न कृतम् ऐश्वर्यया सह सेड उक्तवान् सर्वं मध्ये त्यजतु अहं दुष्टवार्तां न उक्तवान् इति वदतु तदेव समीचीनं भवति भवतु चिन्ता न अहं गृहे अहं गृहे अग्रजेन सह क्षीरं पीतवान् उषत्काले लिखितवान् पञ्चवाक्यानि लिखितवान् उत्तमम् नीतवान् अहं रात्रौ एसी स्थापयित्वा fourth column नीतवान् is I led a few people I took स्थापितवान् तत्तु न भवति एसी स्थापितवान् इत्युक्ते ऐ प्लेस्ड् और ऐ भवतु ह्यः मध्याह्नकाले मम मित्रं दृष्टवान् इति पदस्य क्रमया वयं गच्छामः भवतः वाक्यमपि तत्र योजयितुं शक्नुमः अनन्तरं षड्वादने मम कार्यालये संस्कृतकक्षायां गतवती
कार्यालयात् इदानीमेव अद्य वयं पश्यामः शी सेड शी लेफ्ट फ्रॉम देयर शी केम तदेव वक्तुम् इच्छति किल पंचमी विभक्ति अद्य वयं कुर्मः चिन्ता न ततः सपाद षड्वादने कार्यालयात् संस्कृतकक्षार्थम् आगतवती अत्रैव आगतवती किल गतवती मीन्स् अन्यत्र गच्छति यू हैव कम यू हैव नॉट गॉन तस्मात् अत्र आगतवती इति कारणेन आगतवती इति वदतु चेन्नै गच्छति चेत् गतवती इति वदतु बिकास् यू आर् कम हियर् नो अहं पचितवती यू ऑलरेडी कुक्ड तदर्थं वदति वा पाकं कृतवती इति वदतु पाकं कृतवती इति वदतु तथैव सुलभाय भवति पाकं कृतवती भवान् अद्य गतसप्ताहे अहं दृष्टवान् जंगल बुक चलचित्रं कतिवारं दृष्टवान् जंगल बुक चलचित्रं दृष्टवान् भवतु अनन्तरं एषः त्यक्तवान् इस् ड्राप्ड और लेफ्ट गत सप्ताहे मम पुत्रः शीतलपानीयं त्यक्तवान् भवतु साहिति खादितवान् किमपि वक्तुम् इच्छति खादितवान् इति अस्ति ऐ एट् सुलभः भवति किल अद्य प्रातःकाले किं खादितवती इति वदतु अहं फलं कदा पंचवादने समयस्य वयं जानीमः वारस्य ह्यः परह्यः किमपि वदतु पास्ट टेन्स टेल इन द पास्ट अहं फलं कदा खादितवती व्हेन खादितवती कदा प्रातःकाले वा रात्रौ ह्यः रात्रौ वा अद्य प्रातःकाले वा तादृशं वदतु भवतु प्राची ज्ञातवान् न्यू ऐ न्यू ज्ञातवान् संस्कृतं ज्ञातवती ज्ञातवती I knew Sanskrit. Kritavan, I did. What did you do? I did. Kritavan. Aham. Kim कृतवती अद्य प्रातःकाले किं कृतवती वदतु अहम् अद्य प्रातःकाले सैक्लिंग कृतवती उत्तमं तादृशं वदतु सैक्लिंग कृतवती इति वदतु तावदेव सैक्लिंग इति वदतु चिन्ता न श्रुतवान् ऐ हर्ड वार्तां श्रुतवान् अहं प्रातःकाले वार्तां श्रुतवान् मार्निंग न्यूज़ भवतु दत्तवान् गेव गतसप्ताहे
iPod. My daughter. अनन्तरं वयं चतुर्थी वयं न दृष्टवते दत्तवान् इति वदतु अनन्तरं तस्मिन् विषये वयं चर्चां कुर्मः गुड् पुत्राय इत्यादि वक्तव्यम् अनन्तरं वयं प्रेषितवान् सेण्ड् प्रेषितवान् मीन्स् सेण्ड् सेण्ट् मित्राय to your friend what did you send? प्रेषितवती उत्तमम् अहम् आचार्याय पुस्तकं ददामि प्रक्षालितवान् क्लीन् or wash अहं किमपि न प्रक्षालितवान् इति वदतु तदपि वक्तुं शक्नोति मित्रे सह न भवतु प्रक्षालितवान् ह्यः आरभ्य प्रकोष्ठस्य प्रक्षालनविषये एव चर्चां भवति इति अहं मन्ये भवतु उत्तमं वाक्यं मिहिरः उत्थितवान् सः अद्य प्रातःकाले 5:30 उत्थितवान् मिहिरः 5:30 ब्रह्ममुहूर्ते उपविष्टवान् सैट् उपविष्टवान् आसन्दः आसन्दे इदमिदानीमेव उपविष्टवान् जस्ट नो I sat इदमिदानीमेव उपविष्टवान् जस्ट नो you came and sat no स्थापितवान् स्थापितवती keep put it somewhere keep एवं स्थापितवान् हाँ प्रतिमां स्थापित पूजागृहे स्थापितवती अद्य प्रातःकाले नूतन प्रतिमां स्थापितवती अहम् अद्य प्रातःकाले नूतन प्रतिमां पूजागृहे स्थापितवती स्मृतवान् एकं श्लोकं स्मृतवान् एकं श्लोकं स्मृतवान् अस्तु किञ्चित् एतत् सरलः एव अभ्यासेन भवति भूतकालप्रयोगः परन्तु भूतकाले अस्ति भवति इति तस्य भूतकालस्य विषये अस्माभिः ज्ञातव्यं किमर्थम् इत्युक्ते इफ् देर् इस् नो अदर् वर्ब् अस्ति वयम् उपयोगं कुर्मः कानिचन सन्दर्भेषु अस्ति इति तस्य भूतकालस्य ज्ञानम् आवश्यकं तस्मात् तस्मिन् विषये वयं जानीमः राजा आसीत् राजा अस्ति राजा आसीत् अस्ति इति पदस्य क्रियापदस्य भूतकालः आसीत् आसीत् राजा नलो नाम वीरसेन सुतो बलिः इति नलोपाख्यानस्य प्रथमश्लोकः अस्ति आसीत् अस्ति इति पदस्य आसीत् सन्ति इति पदस्य बहुवचनम् आसन् तस्मिन् प्रकोष्ठे बहवः आसन् सो यदा कदापि एतस्य उपयोगम् अत्यावश्यकं भवति तस्मात् तत् वयं पश्यामः अस्ति एकवचनं वर्तमानकाल तस्य भूतकालप्रयोगः आसीत् आसीत् राजा नलो नाम नल इति नाम राजा आसीत् गतमासे यदा अहं चेन्नै गतवान् गुरवः तत्र आसीत् एवम् अस्ति इति पदस्य भूतकालप्रयोगः आसीत् बहुवचनस्य अत्र अस्ति आसन् सन्ति इति पदस्य आसन् अस्मि अहम् अस्मि अहम् आसम् एतत्तु उत्तमपुरुष फस्ट् पर्सन् एतत्तु
प्रथम पुरुषः which is third person. तस्मात् अहम् अस्मि, गतमासे अहं बेंगलूर USA मध्ये आसम्. I was there. अस्मि, आसम्, स्मः, वयं सर्वे आस्म. We were all there. उत्तम पुरुषस्य बहुवचनं भूतकाले. अस्ति इति भवति अपि उपयोगं कुर्मः, तस्य अपि आवश्यकं. भवति अस्ति समानतया यदा कदापि उपयोगं भवति. तस्मात् भवति इति पदस्य अभवत्, भवति इति पदस्य भूतकालप्रयोगः अभवत्. भवामि इति अहं भवामि, तत्र अहम् अभवम्. गतमासे अहम् अभवम्. समानतया उपयोगं कर्तुं शक्नुमः. अहम् अस्मि, I am there, I am. I was there, I am. Am. Asmi, asam. Plural, smaha. And asma. No. Similarly, bhavati, abhavat, bhavami, abhavam. Bhavati iti padasya bahuvachanam bhavanti, tasmat abhavan. वयं सर्वे तत्र आसन् अथवा वयं सर्वे तत्र अभवन्. थर्ड पर्सन. आसन् अथवा प्लूरल, आसन् अथवा अभवन्. वयं सर्वे तत्र अभवन् अथवा वयं सर्वे तत्र आसन्. अहं तत्र आसम्, वयं तत्र आस्म, अथवा वयं अहम् अत्र अभवम्, वयं सर्वे तत्र अभवाम. जस्ट यू हैव टू नो. किमर्थम् इत्युक्ते एतस्य क्रियापदस्य अपि उपयोगः भवति इति कारणेन, तत् अस्मिन् पङ्क्त्यां नास्ति इति कारणेन अहं किञ्चित् तत् विषये उक्तवान् अस्मि. अग्रे गच्छामः. इदानीं पेज् 72 भाषाप्रवेशः पुस्तकस्य. अत्र पश्यन्तु, भूतकालप्रयोगस्य किञ्चित् वयं प्रयत्नं कुर्मः. इतः वयम् आरम्भं कुर्मः. भवति. अत्र प्रथमं पश्यन्तु. अहं संस्कृतभारत्याः कार्यालयं गतवान् इति अस्ति. संस्कृतभारत्याः सर्वे एतत् नीतवन्तः. पेज् 72 मध्ये अस्ति. item 4 under page 72. अहं संस्कृतभारत्याः कार्यालयं. गम् इति धातु अस्ति. गम् इति धातु, तस्य भूतकालप्रयोगः गतवान्. गम् इस् द verbal root धातु, तस्य भूतकालप्रयोगः गतवान्. तादृशम् अन्यस्य वयं वदामः. द्वितीयं त्वम् इति, तत्र यत्र त्वम् अस्ति तत्र भवान् इति वयं योजयामः. त्वं पदस्य इदानीं वयम् अभ्यासं न कुर्मः. भवान् इति चिन्तयन्तु. भवान् तत्र कदा गतवान्? भवान् तत्र कदा गतवान्? When did you go there? अनन्तरं वयं संस्कृतकथां, वयं बहुवचनम्, अहं न, वयं श्रुतवन्तः, श्रुतवान्, श्रुतवन्तः. बहुवचनं श्रुतवान्, श्रुतवन्तः. किमर्थं? ते वयम्, अहं न, वयं सर्वे. तस्मात् बहुवचनं. तत्र ते वयं पुरुषस्य बहुवचनम् इति चिन्तयामः. किमर्थं? ते द्विवचनं न. ते गीतानि गीतवन्तः, गीतवन्तः. ते इति सह पदस्य बहुवचनं, पुल्लिङ्गस्य सह पदस्य बहुवचनं ते अस्ति. ते गीतानि गातवन्तः, गीतवन्तः, क्षम्यतां, गीतवन्तः. अनन्तरं भवति बाला.
यूयम् इति न भवन्तः इति चिन्तयन्तु, तत्र भवन्तः इति चिन्तयन्तु, यूयं न, त्वं यूयम् इत्यादिकं वयं मध्यमपुरुषं वयं न पश्यामः। भवन्तः भवन्तः दर्शिनीम् अभ्यासदर्शिनीं कदा क्रीतवन्तः, बयिङ्ग् क्रीतवन्तः। अनन्तरम् आवां मेक् इट् वयं, वयम् इति वयं चिन्तयामः, बहुवचनमेव वयं चिन्तयामः, द्विवचनं न। आवाम् इति द्विवचनं, परन्तु वयं वयम् इति चिन्तयामः। बाट् क्रयणं नो, क्रेतवन्तः भवति वा क्रेतवन्तः वा क्रीतवन्तः एव, क्रेतवन्तः वा क्रेतवन्तः क्रीतवन्तः, क्रेतवन्तः क्रीतवान् क्रीतवन्तः, क्रीतवन्तः एव भवति। भवतु न न कृ न क्री, क्रेतवन्तः इति अहं मन्ये। भवतु। वयं संस्कृतेन एव पत्रं लिखितवन्तः, लिखितवन्तः, वयं संस्कृतेन एव पत्रं, वयम् इति कारणेन बहुवचनं लिखितवन्तः। अनन्तरं मीनाक्षी, औषधिं दत्तवान्, दत्तवान् दत्तवान्। अनन्तरम् अत्र अग्रे गच्छामः, अत्र गच्छामः। गणेश, अध्यापकः संस्कृतेन एव तत्र पश्यन्तु, अध्यापकः संस्कृतेन एव, तत्र धातु पट् इति अस्ति। पट् धातु तस्य पठितवान् इत्युक्ते रीड्स्, पाठितवान् इति कासल् फार्म् अस्ति, पाठितवान् इति वक्तव्यं। पाठितवान्, पट् धातु, धातु तु पट् एव, परन्तु तस्य कासल् फार्म् पाठितवान्, पठनं पाठनम् इत्यादि वयामः किल, तादृशम्। अनन्तरं यात्रिणः बहु वार्तालापं कृतवन्तः, कृतवान् तस्य बहुवचनं कृतवन्तः। रेल्याने कोलाहलं कृतवन्तः। युवां वयम् इति चिन्तयतु, वयम् अत्र आगतवन्तः, गतवान् गतवन्तः, आगतवान् आगतवन्तः, आगतवन्तः, गतवन्तः आगतवन्तः, न गच्छवन्तः, गतवान्, गम गच्छ, गतवान्। अजीत, संस्कृतगीतानि पुल्लिंगं वा स्त्रीलिंगं वा? स्त्रीलिंग एकवचनं वा बहुवचनं वा? तस्मात् गीतवत्यः, भवती भवत्यः, गीतवती गीतवत्यः। तत्र लिंगं पश्यन्तु, वचनं पश्यन्तु, अनन्तरं निर्णयं कुर्वन्तु। तत्र स्त्रीलिंगस्य बहुवचनं, तस्मात् गीतवती गीतवत्यः, गीतवत्यः। किमर्थम् इत्युक्ते स्त्रीलिंगस्य बहुवचनमिति कारणेन। अन्तिमं त्यजतु, अनन्तरं पश्यामः। भवतु, तद्द्वौवचनं भवति, वयं पश्यामः। अग्रे गच्छामः। तावत् कियत्पर्यन्तं गतवन्तः? तत् वयं त्यजामः। अन्तिमे एकं कथामस्ति, विशेषतया एकं कथामस्ति, पेज् 77, प्राणादि संस्कृतिः इति, तदेव। तस्य प्रत्येक एकं वाक्यं वदामः, उत्तममस्ति, लघुवाक्यानि, सर्वं भूतकालप्रयोगः, तस्मात् वयं पश्यामः। प्रथमवाक्यं, पूर्वं श्रीहर्षः भारतस्य चक्रवर्ती आसीत्। अस्ति इति पदस्य भूतकालप्रयोगः। यदि अर्थस्य न अवगमनम् अस्ति पृच्छन्तु, यदि सर्वे अर्थम् अवगतवन्तः अग्रे गच्छामः।
एकम् एतद् वाक्यस्य अर्थम् अवगतम्? पूर्वे श्रीहर्षः भारतस्य चक्रवर्ती आसीत्। अनन्तरं तस्मिन् काले ह्युन्-साङ्ग् नाम चीनादेशीय यात्री भारतम् आगतवान्। तस्मिन् काले सप्तमी विभक्ति, काले सप्तमी, तस्मिन् आल्सो सप्तमी। तस्मिन् काले, ड्यूरिंग दैट टाइम, इन दैट टाइम, ह्युन्-साङ्ग् नाम चीनदेशीयः यात्री भारतम् आगतवान्। अस्तु, अनन्तरं स भारते अनेकेषु स्थलेषु अटितवान्। अटितवान् इत्युक्ते went all around. That's why the transport is called Pariyatanam. The corporation, Delhi Transport, Mahanagara Pariyatana किमपि वदन्ति किल, अटनम् इत्युक्ते इट्स् लाइटरिंग इति अपि वक्तुं शक्नुमः। यत्र कुत्रापि अटन् अस्ति इति वयं वदामः, ही इस् लाइटरिंग, परन्तु अत्र ही इस् विजिटिंग। अटितवान्। अनन्तरं जनानां व्यवहारं ज्ञातवान्। जनानां व्यवहारं ज्ञातवान्। He understood the ways of how people are doing things because he traveled widely in the country इति कारणेन जनानां व्यवहारं ज्ञातवान्। भारतीय संस्कृतिम् अवगतवान्। He understood the संस्कृति of the country. भारतीय संस्कृतिम् अवगतवान्। अनन्तरं च संगृहीतवान्। पश्यन्तु, अत्र विविधान् द्वितीय विभक्ति अस्माभिः न दृष्टं, परन्तु द्वितीय विभक्ति बहुवचनं, तस्मात् ग्रन्थान् अपि द्वितीय विभक्ति बहुवचनं। विविधान् धर्मग्रन्थान्, अनन्तरं विविधानि ऐतिहासिक वस्तूनि, नपुंसकलिङ्गस्य बहुवचनं द्वितीय, सर्वम् एवम् अस्ति। च संगृहीतवान्, वेल कलेक्टेड, प्रॉपर्ली कलेक्टेड इति वक्तुं शक्नुमः। संगृहीतवान्। अनन्तरं पूर्वं चक्रवर्तिनं दृष्टवान्। अवगतं? सः स्वदेशगमनतः पूर्वं, बिफोर ही गोes to his own country back, हर्ष चक्रवर्तिनं दृष्टवान्। He met Chakravarti. Drishtwan, he saw. Saw meaning met. He is a king. So, evam. Jananam Vyavaharam Jnatavan. And Avagatavan, both are same. No, itukte Jnatavan, Avagatavan, and Avagatavan is understood. Jnatavan is new. Jnatavan is new. So, we can use it appropriately. Avagatavan is understood. Samskriti asmavi avagantavyam. Okay. एवं समानतया उपयोगं कर्तुं शक्नुमः। तत्र भिन्न प्रयोगस्य प्रदर्शनी अस्ति तत्र। अनन्तरं तं स्वानुभवं निवेदितवान्। तं स्वानुभवं निवेदितवान्। स्व प्लस अनुभवं स्वानुभवं, संध्यां दीर्घः भवति। स्वानुभवं निवेदितवान्। He met the king and narrated his own experiences. तं द्वितीय विभक्ति, सः द्वितीय विभक्ति स्तम्। अद्य वयं पश्यामः द्वितीय विभक्तिं। तावत् पर्यन्तं किञ्चित् अद्य पश्यामः वयं। अनन्तरं तत्र गच्छामः। ततः गोविन्दराज महोदय, ततः आरम्भं कुर्मः। अनन्तरं पुस्तकं नास्ति भवतः समीपे? अस्तु, भवती वदतु कृपया। अनन्तरं तस्मै कृतज्ञतां समर्पितवान्। अवगतं? He was thankful to him. कृतज्ञतां समर्पितवान्. He offered his gratitude. अनन्तरं सम्मानितवान्, सम्मानं दत्तवान्। तस्मै हर्षः अपि, he is a king, no? So he presented him. सम्मानं दत्तवान्, सम्मानितवान्। अनन्तरं सम्मानितवान्, not from the perspective of respect. No. Sammanam means give you some gifts, give you something when before you. Sammanam, recognizing you. एतत् सर्वं कर्तुं उपयोगं कर्तुं शक्नुमः। अनन्तरं तस्मै अनेकान् उपहारान् दत्तवान्। अनेकान् उपहारान् दत्तवान्। He gave a lot of things to him also. दत्तवान्। अनन्तरं
स्थापितवान्. So तस्य प्रयाणाय नौकां व्यवस्थापितवान्. He arranged, व्यवस्थां कृतवान्. For him to go back, he arranged a boat also. नौकां व्यवस्थापितवान्. अनन्तरं items. Upakaram means different item. No, upa aharam. Idu kara idu. Ahara. Ahara idu. Upa ahara. Anantaram. Rakshanartham योधान अपि प्रेषितवान्. 20 योधान् इत्युक्ते कः? 20 योधान् इति कः अर्थः? 20 soldiers or warriors. ये युद्धं करोति ते योधाः. योधान् इत्युक्ते warriors. In other words, soldiers. रक्षणार्थं, to for his safety. अनन्तरं भटाः एतस्यां नौकायां विविधाः भारतीय धर्मग्रन्थाः सन्ति. सो प्रयाण आरंभ समये as they are about to start their journey, आरंभ समये योधान् उद्दिश्य pointing or directing towards the soldiers, भो भटाः. भो is the हे. आङ्ग्लभाषायां हे इति वदामः. तस्य किञ्चित् गौरवेन भो इति मर्या गौरवेन वक्तव्यं भो इति. भो भटाः, हे सोल्जर्स्, एतस्यां नौकायां विविधाः भारतीय धर्मग्रन्थाः सन्ति. अवगतं? साक्षात् डिफरेंट टाइप्स ऑफ थिंग्स आर देयर. अनन्तरं वस्तूनि च सन्ति. रियल what do you call it as historical, what do you call it as, not vintage, antique. So a lot of antique also is there. ऐतिहासिक वस्तूनि च सन्ति. अनन्तरं संस्कृतेः प्रतीकानि अमूल्यानि च. प्रतीका इत्युक्ते सिंबल और रिप्रेजेंटेशन. सो भारतस्य प्रतीकानि अमूल्यानि, प्राइसलेस. मूल्यं मीन्स प्राइस, अमूल्यं मीन्स प्राइसलेस. अमूल्यानि प्रतीकानि च. अतः भवान् गिरीश. भवतां कर्तव्यं. सो इट इज यू मस्ट. कर्तव्यं इत्युक्ते मस्ट इति. ಖಂಡಿತ ಹಿ ಮಾಡಬೇಕು ಅಂತ ಕನ್ನಡ ಭಾಷೆಯಲ್ಲಿ ಹೇಳ್ತಾರಲ್ಲ, ಅದಕ್ಕೆ ಕರ್ತವ್ಯಂ ಅಥವಾ ಕರಣೀಯಂ ಏವಮಸ್ತಿ. तत् विशेषण पदम संबंधम वक्तव्यम. कर्तव्यम भवतः कर्तव्यम. इट हैज टू बी डन बाय यू. यू हैव टू प्रोटेक्ट इट बिकॉज दे आर ऑल ऐतिहासिक वस्तूनि अमूल्य ग्रंथानि इति कारणेन. अनन्तरं सर्वे नौकायाम् उपविष्टवन्तः. नाविकाः नौकां चालितवन्तः. चालितवन्तः इत्युक्ते driven or steered or driven. Chalayati means one who conducts or drives or steers. Depending upon the context we can. Sanchalakaha is one who drives the whole thing and takes and so on. Chalitavan sat. All of them sat. Bhavato. Upavishtavantah. They all sat. He steered the boat. Anantaram kritavantah. So for many days, na ekah anekah, not one day, many days. Aneka dina paryantam, for many days comfortably they were having their journey. Anantaram akasmat मारुतस्य प्रभावम् अनुभूतवन्तः. चण्डमारुतः इत्युक्ते this bad wind, which is चण्डमारुतः, which means cyclone or storm or something. अनुभूतवन्तः, अनुभूतवन्तः, experienced.
they experience some cyclone, something like that. Anubhutavantah. Anantaram? Dolayamana abhavat. Rocking. Dola is rocking. So dolayamana abhavat. It started rocking. Akasmat, just suddenly or just like that? In case. No, not in case. Suddenly. Anantaram? Apaya shankam praptavantah. Shanka ityukte kaha artha? Doubt. Apaya shankam. They all became very worried, scared. Actually, apaya shankam means there's some danger. They started sensing some danger. The doubt that there is some danger. Evam. Apaya shankam praptavantah. Obtained. Means they started feeling like that. Iti artha. Anantaram? Uktavan Naukayaha Adikaha asti. So the leader of the boat, Pradhana Navikaha, the chief of the boatman was very worried. Pradhana Navikaha Uktavan Naukayaha Baraha Adikaha asti. The weight is too much. Baraha Adikaha asti. Jatiti Pustakani Aitihasika Vastuni cha Kshipantu. Kship is to throw. So Jatiti immediately throw all these antique Amulya Grantaha Antikapi because weight is too much. So throw everything into the sea because the boat has started rocking iti. Rakshantu iti. So protect your life, and the only way to protect your life is throw all these because the total weight has to come down. Tasma swapranam rakshantu iti saha adeshaha dattavan. Pradhana naika nauk iti. Bitaha is one who is afraid. Biti na? Bitaha, one who is afraid. Out of fear, na? One who is thus. Iti is thus. It's a quote. Thus. Pariksha kalaka. Tatra mudrana doshaha asti. Tatra yoda nayakaha. Not navikaha. Yoda nayakaha. Anantaramapi etasya padasya upayogaha asti. The leader of the soldiers, Yodanayakaha Uktavan Yodaha, hey soldiers, Yeshaya Asmakam Agni Pariksha Kalaha. It's a testing time. Agni Pariksha is a proverb, it's a certain usage to say testing time. Agni Pariksha Kalaha. Samskritehe Asmakam Adyam Kartavyam. So he says, now we are in a deep trouble because the king has told us to, this is where our Samskriti is there. So he is asking us to protect it. We are in a dilemma now. That's what he is saying here. Because this is the primary duty, Adyam Kartavyam. This is our primary duty to protect. But the leader of the boat is saying something else. Anantaram. Sajjaha bhavantu means prepare yourself. Sajji karotu means prepare. So Sajjaha means be prepared. Let us all be prepared because there is a testing time for us. Let us all be prepared iti sahavadati. Samarpanenapi even at the cost of offering our life, we have to protect it. Prana samarpena api. By even offering our life, we have to Anantaram, Govindaraj Mahoday.
नैव नैव नायकस्य वचनं श्रुत्वा तृणमिव एव क्षिप्तवन्तः. नायकस्य वचनं श्रुत्वा, having heard the leader, the Yodanayakah, after hearing him vasanam shruत्वा sarve yodaah, all soldiers, ekai jatiti, immediately ekaikashah, one after the other, one at a time, ekaikashah trinamiva, they just threw in. They see trina, we don't value, they didn't even value their life. Tatra tadrishasya bhavah tatra swasharirameva samudre kshiptavantah, which means they offered themselves instead of offering the books and the antique items, amulyani grantani ityadi na tasya rakshanam karaniyam iti karanena swashariram kshiptavantah samudre ekaikashah. Anantaram भवती वदतु. तं स्वप्राणानि एव समर्पितवन्तः फॉर संस्कृतस्य रक्षणार्थं, संस्कृत्याः रक्षणार्थं, in order to protect the संस्कृति, they actually offered their life. स्वप्राणानि एव समर्पितवन्तः. सर्वं भूतकाल प्रयोगः एकवचन बहुवचन उत्तमतया अस्ति इति कारणेन वयं किञ्चित् पठामः इति. समर्पितवन्तः, समर्पितवान्, समर्पितवन्तः, पुरुषाः बहवः सन्ति इति समर्पितवन्तः. अन्तिमवाक्यं भवान् एव, सः एव. अत्याश्चर्यकरम् एतद् दृश्यं दृष्ट्वा हुयान्साङ्गः अश्रूणि स्रावितवान्. अति आश्चर्यकरम्, अति आश्चर्यकरम्, अत्याश्चर्यकरम्. इट्स सो baffling for him. महान् आश्चर्यः अनुभवति सः. एतद् दृश्यं, this whole scene, दृश्यं दृष्ट्वा, having seen it, हुयान्साङ्ग, that person, netrabhyam, because there are two eyes, netrabdivachanam, netrabhyam, netrabhyam ashruni, tears, shravitavan, he left, he, in other words, tears rolled down his cheek. So sarvam bhutakala prayoga iti kinchit vayam padam, uttamah katha asti iti karanena kinchit vayam patamah. Tadarthameva yavat etavat samayam vayam svikritavantah. Bhavatu sarvam sravitavan, shedding the tear. अस्तु, अग्रे गच्छामः. इदानीं चित्रम् अस्ति, किमपि वाक्यानि वदन्तु. परिचयः अस्ति, भूतकालः, वर्तमानकालः, भविष्यत्कालः, कति कदा, समयस्य संख्या सर्वं भवन्तः जानन्ति. सप्तमी विभक्ति जानन्ति, प्रथमा विभक्ति सर्वं जानन्ति. वदन्तु वाक्यानि. कः आरम्भं करोति? प्रयत्नं करोतु. नगरं, एतत् नगरस्य मुख्यमार्गः अस्ति. एवं वदामः. नगरम् इति वक्तुं, नगरस्य मुख्यमार्गः अस्ति. मेन् रोड् इति वयं चिन्तयामः. वदन्तु. सर्वे अत्र पश्यन्तु. अस्मिन् चित्रे अस्मिन् चित्रे विविधानि वाहनानि गच्छन्ति, सन्ति न गच्छन्ति. इतोपि अप्रोप्रियेट् भवति. सन्ति सत्यमेव, दे आर् गोयिङ्ग्. नो कः चालयति? अस्तु, नरः भवतु. केचन पुरुषाः द्विचक्रिकां चालयन्ति. गच्छन्ति. अस्मिन् मार्गे नराः अपि नार्याः अपि गच्छन्ति. अनेक जनाः
अटन्ति अटन्ति अटन्तः सन्ति मार्गः व्यस्तः अस्ति। किञ्चित् दीर्घं वाक्यं प्रयत्नं कुर्वन्तु। अनेक आपणाः सन्ति, भिन्न भिन्न आपणाः सन्ति। उष्ण उष्णे उष्ण उष्णे बहूनि प्रयत्नं करोतु। बहूनि अस्ति। मार्गे वाहनस्य कारण असीम कोलाहल सन्ति। अतीव कोलाहलः सन्ति। अस्मिन् मार्गे अतीव कोलाहलः प्रचलन्ति कोलाहलाः प्रचलन्ति। क्रौडेड् अधिकजनाः सन्ति इति वदन्तु। अधिकजनाः सन्ति इति वक्तुं शक्नुमः। अनेकानि अनेकाः फलकाः फलकः अनेकानि सूचनाफलकानि सूचनाफलकं बैनर एव अस्ति। भवतु नाम उच्यताम्। अस्मिन् चित्रे अनेकानि आपणानि सन्ति। अनेकाः आपणाः सन्ति। आपणाः सन्ति। भवतु तस्मिन् चित्रे मध्याह्नकाले बहवः जनाः अटन्ति हुवाङ् स्वाङ् अटितवान् किल, अटितवान् इति इदानीमेव वयं दृष्टवन्तः। एतत् भारतस्य एकं नगरम् अस्ति। एकं नगरम् अस्ति। अस्मिन् मार्गे वस्त्रफलके सूचनाः सन्ति। बैनर् वस्त्रफलकम् इति नूतन पदं निर्माणं कृतवान्। सूचनावस्त्रं भवतु। पश्यन्तु, एकस्य पुरुषस्य शिरसि इति नपुंसकलिङ्गं शिरसि वस्त्रं स्थापितवान् अस्ति। one fellow with a towel on his head. मार्गस्य मध्ये वाहनानि सन्ति। अनन्तरं पुनरेकवारं तच्चित्रं कुतः आनीतवान्। उत्तमं। तच्चित्रं कुतः आनीतवान्? गूगल्तः आनीतवान्। भवतु। इति कारणेन वस्त्रम् उपरि स्थाप्य गच्छन् अस्ति सः। अनेक पुराणानि भवनानि अनेकानि पुराणानि भवनानि दृश्यन्ते। उत्तमम्। अस्मिन् मार्गमध्ये एकं विद्युत् स्तम्भम् अस्ति। उत्तमं वाक्यं। विद्युत् स्तम्भम् अस्ति। बहवः सन्ति इति अहं मन्ये। मार्गस्य अन्ते एकः बृहतः वृक्षः अस्ति। पृष्ठतः पश्यन्तु, मार्गस्य पृष्ठतः एकः बृहत् वृक्षकः अस्ति। उत्तमम्। किमस्ति? पोल्यूशन्। भवतु भवतु। अस्मिन् चित्रे अस्मिन् मार्गे आपणः
आपणाः आपणाः सन्ति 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 बहवः तस्मात् सन्ति अस्ति न सन्ति अस्य मार्गे बहवः आपणाः सन्ति बहवः प्रजाः च प्रयाणं करोति भवतु अन्तिमं वाक्यं समयस्य अभावात् सः प्राची प्राची एकनिमिषं तत्र आपणाः सन्ति बहुवचनं किल बहवः आपणाः सन्ति भवती वदतु पितृपुत्रं लभते अस्ति किं कः अर्थः तस्य पोस्टर्स् सूचनापुत्रं सूचनापुत्रम् अस्तु अग्रे गच्छामः समयस्य अभावात् अग्रे गच्छामः किञ्चित् वयं द्वितीयाविभक्तिं पश्यामः अस्माभिः 5 दिनम् अभवत् तस्मात् किञ्चित् अग्रे गन्तव्यम् अस्माभिः भवतु नाम संस्कृतभाषे लिङ्गस्य कारणं का संस्कृतभाषे लिङ्गस्य कारणं कः how do you determine no what is the reason or what is the purpose no सर्वासु भाषासु लिङ्गस्य प्रयोगः अस्ति एव लिङ्गाः सन्ति इति कारणेन लिङ्गस्य प्रयोगः अपि आवश्यकम् अस्माकं प्रकृत्यां लिङ्गस्य प्रवृत्तिः अस्ति एव we have gender in life तस्मात् भाषायामपि लिङ्गस्य आवश्यकमस्ति but for all nouns which even for jada तदर्थमेव अहम् उक्तवान् लिङ्गस्य निरूपणम् अन्यथा अस्ति लिङ्गस्य आवश्यकमस्ति कथं वा लिङ्गस्य निरूपणं कुर्मः इति तत्र एव भेदः सर्वासु भाषासु लिङ्गस्य उपयोगं भवति एव कथं वा लिङ्गस्य निर्णयं कुर्मः इति एतस्मिन् विषये एव भेदः तदेव अहम् उक्तवान् प्रातिपदिकस्य अन्तं दृष्ट्वा लिङ्गस्य निर्णयं करणीयम् इति पद्धतिः तत् उपयुज्य एव अस्माभिः करणीयम् So why do you need linga is not a question. Why is linga determined like this is a question. अनन्तरं वयं तस्य विषये वयं पश्यामः अस्तु राजेन्द्रः विद्यालयं गच्छति विद्यालयः प्रथमा विभक्ति पुल्लिङ्ग एकवचनं विद्यालयं विद्यालयः विद्यालयं रामः रामं कृष्णः कृष्णं तत्र बहवः स्तोत्राणि यदि भवन्तः पश्यन्ति द्वितीयविभक्त्यां भवति नो चेत् चतुर्थीविभक्त्यां भवति रामं भजे श्यामलं सर्वं द्वितीयविभक्त्याम् अथवा चतुर्थीविभक्त्यामेव श्लोकाः सर्वे भवति पश्यन्तु भवन्तः राजेन्द्रः सो विद्यालयः प्रथमाविभक्ति विद्यालयम् अं भवति you add it becomes द्वितीया विभक्ति सा एकं गीतं गीतवती गीतं गीतवती which sentence she sang one song एकं गीतं गीतवती गीतं भवन्तः सर्वे संस्कृतं पठन्तु संस्कृतं द्वितीया विभक्ति अपि संस्कृतं पुस्तकं द्वितीया विभक्ति अपि पुस्तकं रामः द्वितीया विभक्ति रामं नेत्रम् उपनेत्रं द्वितीया विभक्ति उपनेत्रम् अम् इस् आल्रेडी देयर इन द प्रथमा विभक्ति फॉर नपुंसक तस्मात् द्वितीया विभक्ति अपि तादृशमेव भवति पुस्तकं द्वितीया विभक्ति पुस्तकं रामः द्वितीया विभक्ति रामं विद्यालयः द्वितीया विभक्ति विद्यालयं चिकित्साला स्त्रीलिङ्गं वयं पश्यामः इदानीं वयं पुल्लिङ्गस्य प्रयोगं वयं पश्यामः नपुंसकस्य अपि प्रायशः एवमेव भवति so we'll see then I'll tell रामचन्द्रः गुरुं नमस्कृतवान् रामचन्द्रः गुरुं नमस्कृतवान् गुरुं वन्दे गतमासे अहं हरिं चेन्नै नगरे दृष्टवान्
See, Gatamasa, Chennai Nagare are all frills. It is only explaining more. Visheha atra kim? Aham harim drishtavan. Aham harim drishtavan eva visheha. Anya sarvam tasya padding bhavati. Gatamase, Chennai Nagare. Eta sarvam padding bhavati. Sakshat kim bhaktum ichami? Aham harim drishtavan. Gatamase, Antima Bhanuvasare, Shayankale, Eta sarvam bhaktum shaknumah. Ratrau, Bhojana Samaye. These are all padding. Drishtavan is meeting. Met. Milati. Past tense. Militavan iti vaktavyam. That is That is also there. seeing, meeting. Okay, so Drishtavan is seeing. Seeing, meeting. Militavan api vaktum shaknumah. Pashyati is Partamana kala. Bhuta kala. Tasya dhatoho Bhuta kale drish bhavati. No, patantu is prarthana. Kripaya patantu. That mood, it is not a tense, it is a mood. Request. That tense na mood. Kripaya patantu. Bhanta sarve kripaya samskritam patantu iti tatra pradanyah kalasya na. Bhavasya. Mood. Chennai Nagare iti ekam padam vaktavyam tatra dash karaniyam uttamam vakyam Chennai Nagare iti ekah eva padam asti no chet etasya api saptami kritva etasya api karaniyam satyam bhavata uktam satyameva atra dvitiya vibhakti if I go to Panini and Vyakarana tad kim vadati yet kimapi bhavatu Karta, Swatantra Karta. Karta is independent. Aham, it needs no support. Ramaha, Krishnaha, Tat Karta, the doer. Kimapi Kriya Bhavati. Atra Kim Kriya Bhavati? Gamana Kriya. Gacchati. Atra Gacchati iti Kriya Bhavati. And Dvitiya Bhakti is the object. Kim Bhavati itukte Karta Tata Kriya. Etasya connection yet karoti tateva karma. Karma. It's called karma, object. Subject, object, verb. Iti vaktum shaknumah. Etasya gamana kriya Rajendraha karoti. Etasya paraspara sambandham yena dwara bhavati. This is saying, this is connecting these two. Pratyekasmin pashyanto. Atra kriya ganam karoti. Sa karoti. Ubayoha sambandha atra asti. This is the one which is connecting these two. The karma iti vadamaha. Tasmat yatra kutra api kriya padam asti. Anantaram karta bhavati eva. So etayoha sambandha karma. Kim uddeshya bhavantah kriyam kurvanti iti kim prayojanartham vayam kriyam kurmah iti yadi vayam pashyamah tateva dvitiya vibhaktyam karaniyam. Sulabhata, there are a lot of complications on that. Asmin sandarbhe tasarvam asmavina karaniyam. Level 1. Evam vayam chintayama. Tasmat eva namaskaromi. Aham namaskaromi. Ramachandra namaskaroti. Tasya sambandha yena dwara bhavati. Prayojanam yena dwara bhavati. Etat kriya, etat uddeshya bhavati. Tasmat dvitiya vibhaktyam karaniyam. Avagatam? That is how we will have to look at how to get the Dvitiya Vibhakti. Kinchit etat sarvam pullinge asti. Vakyam vadantu. Naiva. Dvitiya Vibhaktiyaha pullinge asti. Or napumsake asti. Red, whatever is in red. Aham karyalayam pratidinam. Do a lot of padding. Aham pratidinam karyalayam karyanena. Start padding your sentence. Aham pratidinam karyanena karyalayam gacchami. Dirgham vakyam abhavata. Bhavantah jananti. Tat upayogam kurvantu. Upayogam kurvantu. The karanasya upayogam eva connection bhavati. Upayogam kurvantu. Eka nimisham.
that will come in both the connectors. Pratidinam Vidyalaya gacchati. हाँ, प्रतिदिनम तो दिनम दिनम इज प्रतिदिनम, तत्व अन्य. विद्यालयम गच्छति इज द कर्म, कर्म इज विद्यालय. प्रतिदिनम कर्म न. हाँ, वेदाः, हाँ, वेदाः धर्मं बोधयन्ति. उत्तमं वाक्यं. द बोधन क्रिया through dharma it is happening. Veda is the karta which is doing it. Bhavatu. Uttamam vakyam. Anantaram. सायंकाले षड्वादने संस्कृतं पठामि उत्तमं पैडिंग अभवत्. प्रतिदिनं सायंकाले षड्वादने संस्कृतं पठामि. दीर्घं वाक्यं have to do only like this. Start adding. Take karma, karta, kriyapada. Start adding other things. पश्यन्तु, तदेव भवति अत्र सर्वत्र. न्यूनात् न्यूनं कर्म, कर्ता, क्रियापदम्, अनन्तरं सर्वं फ्रिल्स् कुर्वन्तु. दीर्घं वाक्यं भवति. अनन्तरं अहं प्रतिदिनं कक्षाम् आगच्छामि. आगच्छामि. अहम् उक्तवती किल? अहं गच्छामि वा गच्छति वा? गच्छामि. अनन्तरम् अहं प्रातःकाले सार्धपञ्चवादने आनन्दमयी भागवते वेदपाठे पठन्तु गच्छामि. पठितुं गच्छामि. वेदपाठं पठितुं गच्छामि. उत्तमं वाक्यं. पठितुं गच्छामि. पाठं पठितुं. पाठं कर्म भवति तत्. प्रकोष्ठं कर्म नैव. आगमन क्रिया. You are coming. We are all coming. We are all doing an act called coming. The koshtam is connecting these two. आगतवन्तः, आगतवान्, आगच्छामः, किमपि भवतु. चतुर्वादने अत्र पूजां द्वितीया विभक्ति कृत्वा अस्ति किल, तस्य प्रयोजनं पूजां भवति. पूजां कृत्वा. उत्तमं. प्रतिदिनं विहाय अन्यत् किमपि वदामः. प्रतिदिनं वयम् एतदेव वक्तव्यम्. अन्यत् किमपि छात्राः शालां प्रविशन्ति. हस्ते स्यूतं स्वीकृत्य शालां प्रविशन्ति. वदतु किमपि द्वितीया विभक्ति. Look at here. Mandiram gatva, tatra gatva karyasya mandiram karma bhavati. Ishwaram pujayami. Puja karyate ishwaram bhavati. Tatra karma bhavati. Pashyantu. प्रत्येकस्य क्रियापदः अस्ति, तस्य सम्बन्धः कर्मः भवति एव. एवं भवति. उत्तमं वाक्यं. सपर्या किं वदति? अहम् ऐश्वर्या सह गच्छामि इति न वदतु, अन्यत् किमपि वदतु. ऐश्वर्या सह न गच्छामि इति न वदतु. किञ्चित् समयं स्वीकृत्य भवान् वदतु. मम कार्यालये दूरे अस्ति कारणेन मिनिमम. यू गो मिनिमम. अल्प गच्छामि न, न्यूनं गच्छामि. अल्पं न भवति, न्यूनम् इति वक्तुं शक्नुमः. अहं गच्छामि. भवान् एव गच्छति. कार्यालयं न गच्छति, भवान् एव गच्छति. तस्मात् कर्ता पश्यन्तु. अहं तस्मात् गच्छामि एव भवितव्यं. तस्मादेव अहं वदामि, न्यूनात् न्यूनं संस्कृतपदम् अस्मि पर्याप्तं. संस्कृत एकं वाक्यं समाप्तम्. अस्मि, अहम् अस्मि पर्याप्तम्. अहम् अत्र अस्मि. एवं यू कैन इन्क्रीस्. अहं कर्ता पश्यतु. अस्तु, अग्रे किञ्चित् गच्छामः. एकं गतमासे
सङ्गीतसभायां सम्मानितवन्तः उत्तमं तदपि उत्तमं वाक्यम् उत्तमं भवान् गिरीश पश्यतु श्रीकृष्णः रणरङ्गे रथं स्थापितवान् so the act of stopping is connected to with Krishna through the ratha so ratha is in Dvitiya Vibhakti saparya lekanim कर्मद्वयम् अस्ति अत्र गमनस्य आपणः आपणीयम् इति मया असमीचीनतया उक्तम् आपणः वयम् अग्रे गच्छामः इतोपि अवकाशः अस्ति अस्माकम् आचार्यः वेदान्तविचाराणां तथा संस्कृतभाषा प्रयोगस्य च वर्धनं कर्तुम् अतीव प्रयत्नं करोति महान् सन्तोषस्य विषयः उत्तमं वाक्यमपि च अस्तु इदानीं स्त्रीलिङ्गस्य पश्यामः द्वितीयविभक्ति इस् द ईजियेस्ट् स्त्रीलिङ्गस्य वयं पश्यामः तत्रापि आम् एवं भवति आ इति अस्ति परः अम् तत्र योजनं भवति एकनिमिषम् वयम् अहम् अद्य रोटिकां खादामि सः उक्तवान् अहम् अद्य रोटिकां खादामि रोटिकां so the act of eating is connected with me through roti रोटिकां खादामि तस्मात् रोटिका द्वितीया विभक्त्यां करणीयं स्त्रीलिङ्गम् आकारान्त स्त्रीलिङ्गः पण्डितः भानुवासरे भगवद्गीतां पाठयति प्रति भानुवासरम् इति अपि वक्तुं शक्नुमः भानुवासरे भगवद्गीतां पाठयति पाठनक्रिया आचार्यः सम्बन्धः भगवद्गीता भवति तस्मात् द्वितीया विभक्ति मुनिः स्नानं कर्तुं नदीं गच्छति रामः प्रतिदिनं तस्य मातरं नमस्करोति ऋकारान्त माता माता इति तस्य मातरं मातृ शब्दस्य मातरम् अस्तु इदानीं मध्ये प्रथमा विभक्ति अस्ति इतः एकं पदम् एतस्य द्वितीया विभक्ति करणीयं किमर्थम् इत्युक्ते तत्र क्रिया अस्ति कर्ता अत्र अस्ति क्रिया अत्र अस्ति तत्र मध्ये कर्म अस्ति तस्मात् योजयित्वा वदन्तु वयम् इतः प्रारम्भं कुर्मः झटिति वयं गच्छामः गोविन्दः सः कर्ता फलं खादति गोविन्दः फलं खादति फलं प्रथमा विभक्ति अपि फलं द्वितीया विभक्ति अपि फलं किमर्थम् इत्युक्ते नपुंसकलिङ्गं तस्मात् पश्यन्ति न भवति किमर्थम् इत्युक्ते लता एका एव पश्यन्ति बहु पश्यति इति वदतु चिन्ता मा चित्रं पश्यति किमर्थम् इत्युक्ते पश्यन्ति असमीचीनं भवति बहुवचनं तत् भवतु वाक्यं तु उत्तमं लता क्षीरं पिबामः वयं लता क्षीरं पिबति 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 पिबामः न भवति पिबामि अपि न भवति पिबति गणेश नायकाः चित्रं नायकाः इति पुल्लिङ्गस्य बहुवचनं नायकाः चित्रं पश्यन्ति अहं वाक्यानि पठितवन्तः अहं पठितवान् अहम् इति उक्तवान् किल पठितवान् अहं वाक्यानि वयं वाक्यानि पठितवन्तः उत्तमम् सैनिकः सैनिकः
आपणः आपणः सैनिकः आपणः आपणः लिखम् आपणम् आपणम् कृतवन्तः सैनिकः तद् न करोति भोः गतवान् इति वदतु अन्यत् वक्तुं किञ्चित् कष्टं भवति भवन्तः उद्योगं भवन्तः उद्योगं गतवन्तः उद्योगार्थं गतवन्तः इति वक्तव्यम् उद्योगं गतवन्तः न भवति किञ्चित् अन्यथा भवति बालिका बालिका इस् एका पश्यति पश्यति दीपं प्रज्वालयति एका एव इति कारणेन प्रज्वालयति तत्र बहुवचनमस्ति प्रज्वालयति द्विचक्रिका चालितवत्यः उत्तमं तत्र स्त्रीलिङ्गस्य द्विचक्रिकां कर्म महिलाः द्विचक्रिकां चालितवत्यः they were driving बहवः भवत्यः प्रश्नं भवत्यः इति स्त्रीलिङ्गस्य बहुवचनं भवती इति तस्य बहुवचनं तस्मात् पृष्ठवत्यः भवत्यः प्रश्नं प्रश्नः न प्रश्नं द्वितीया विभक्ति कार्यं कृतवन्तः उद्योगं कृतवन्तः अपि वक्तुं शक्नुमः अन्तिमं कार्यं सैनिकः न करोति करोति अत्र नास्ति वत् कर्तुं शक्नुमः वयं शाप् अस्तु भवती किमपि वयं कार्यं कृतस्य नास्ति तत्र किल कृतवन्तः इति वक्तव्यम् अत्र कृतवती इति अस्ति वी कैन चेंज I made sure at least there is one possibility for all of them तावदेव मया कृतं महिलाः दीपं प्रज्वालयन्ति महिलाः दीपं महिलाः प्रतिदिनं प्रातःकाले सायङ्काले अपि च दीपां प्रज्वालयन्ति एतत् सर्वं वक्तुं शक्नुमः हेडिङ्ग् भवतु अग्रे गच्छामः इदानीं क्रियापदस्य परिचयः अभवत् भवति गच्छति गच्छतु गतवान् एवं सर्वं क्रियापदस्य वर्ब संस्कृतस्य एकं वैशिष्ट्यम् अस्ति प्रथमदिने एव मया उक्तं यदि उपसर्गस्य योजनं कुर्मः इट गेट्स वेरी पावरफुल उपसर्गः बाय डेफिनिशन इज वन व्हिच इज प्रीफिक्स्ड अग्रे एव स्थापनीयं क्रियापदः अस्ति तस्य अग्रे स्थापनीयं तत् बलात् अन्यत्र नयति इति वदन्ति इट टेक्स यू समवेयर दैट इज द पावर ऑफ देयर 22 उपसर्गास् 22 उपसर्गाः सन्ति वयं तस्य अति उपयोगं कुर्मः तस्मिन् विषये वयं न चिन्तयामः इदानीं तत् पश्यामः कियत् तस्य वैशिष्ट्यम् अस्ति कियत् एक्स्प्रेसिव् भवति इति वयं पश्यामः अत्र पश्यन्तु नयति आनयति आ इति अटैच कृतं तत्र स्मरति विस्मरति स्मरति ऐ रिमेम्बर् विस्मरति ऐ फर्गेट् सो एतस्य सर्वस्य अर्थः अन्यथा भवति अपोजिट् क्रियापदस्य 2-3 पैटर्न्स् अस्ति एतत् एकं पैटर्न् अस्ति तत्र यदि उपसर्गं वयम् उपयोगं कुर्मः तस्य अर्थः
अन्यथा भवति, अपोजिट् इति वक्तुं शक्नुमः। पश्यन्तु अत्र नयति टेक्स्, आनयति ब्रिङ्ग्स्, स्मरति रिमेम्बर्स्, विस्मरति फर्गेट्स्, तिष्ठति सिट्स्, उत्तिष्ठति गेट्स् अप्, गच्छति गोस्, आगच्छति कम्स्। सो क्रियापदस्य प्रथमः नियमः अग्रे स्थापनीयम्, क्रियापदस्य अग्रे उपसर्गस्य स्थापनीयं प्रथमः नियमः। द्वितीयः प्रापर्टी, केचन क्रियापदस्य उपसर्ग यदि वयं मिलित्वा उपयोगं कुर्मः तस्य अर्थः अन्यथा भवति, रिवर्स्। द्वितीयः अर्थस्य पोषणं भवति, इट् स्ट्रेंथन्स् द मीनिंग इवन मोर। तुष्यति संतुष्यति, तुष्यति itself is happy, संतुष्यति makes it even more। एवं द्वितीयः गणः अस्ति, तत्र यदि वयम् उपसर्गं स्थापयामः क्रियापदस्य मूल अर्थं किम् अस्ति तस्य पोषणं करोति, इट् प्रोटेक्ट्स् इट् एंड मेक्स् इट् इवन मोर बेटर। पश्यन्तु अत्र हरति, संहारम् इति वदामः, सम्यक् हरति, किल्स् हिम् पक्का, सम्यक् हरति इति संहारम्, हरति संहरति, गृह्णाति संगृह्णाति, सर्वं सम्यक् इति उपसर्ग, सम् इति पदस्य उपसर्गस्य एव भवति तत्र। गृह्णाति ही टेक्स्, संगृह्णाति टेक्स् इट् प्रॉपर्ली, पक्का संगृह्णाति। पालयति परिपालयति, सो द पालन क्रिया इतोपि विशेषतया तत्र प्रदर्शितमस्ति, परिपालयति इत्युक्ते पालनम् इतोपि विशेषतया उक्तमस्ति तत्र, परिपालयति। पृच्छति, तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया, परिप्रश्न परिपृच्छति इति भगवद्गीतायाम् अस्ति, तद्विद्धि प्रणिपातेन परिप्रश्नेन, प्रश्नेन परिप्रश्नेन मेक्स् इट् इवन मोर सेवया इति। उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनः तत्त्वदर्शिनः इति अस्ति भगवद्गीतायां, तथा परिप्रश्न। परिपूर्ण पूरयति, परिपूर्ण अपि तादृशमेव, पूरयति तत् कृतन्ता एव एवं सर्वं भवति एव। तुष्यति संतुष्यति, तुष्यति itself is making you happy, संतुष्यति is even more happy. No, it's a nice usage. पश्यन्तु, वयं साधारणतया एतस्य उपयोगं कुर्मः, अत्र पश्यन्तु उपसर्गस्य कीदृशस्य कार्यं करोति इति। तृतीयः अंशः अस्ति उपसर्गस्य, अत्र पश्यन्तु, धावति, अन्यत्र नयति, किञ्चित् it takes you a little more somewhere, extends the meaning in a slightly different sense. Original sense is retained, idopi kinchit reverse iti na vaktum shaknami, etat sarvam reverse bhavati, etat poshayati, etat reverse iti na vaktum vadamah। मूल अर्थः किम् अस्ति तद् किञ्चित् तस्य स्कोप इन्क्रीस् भवति। धावति अनुधावति, he runs behind you, अनुधावति, if two are running, द्वितीयः अनुधावति, follow, anu means follow, अनुजः, तस्मात् एव अनुजः, one who follows the जन्म अनन्तरं जन्म भवति अनुजः, next to, हाँ, अनुजः, जः is जन्म ना, anu is follows, that's why younger, हाँ, करोति, उपकरोति, उपकारम, the act that does is very near to you, that is called upakara. अपकार means it is creating trouble for you. अपा इति एकः उपसर्गः अस्ति, तत्तु दूरी करोति, एतत् समीपे आनयति, उपकरोति, उपकारम् इति वदामः किल। कुर्वन्तु, अपकुर्वन्तु, टेक इट अवे, मम कष्टान् अपकुर्वन्तु, मम कष्टान् अपकुर्वन्तु। पश्यन्तु अत्र वाट् एवर् इस् द वर्ब फॉर्म यू कैन ऐड, पूर्णम् अपि धातु एतस्य अन्य रूपः एव, परिपूर्णम् इति तदा तस्मादेव आगतम् अस्ति। तत्र न केवलं वर्तमानकाले, अत्र स्मृतवती, विस्मृतवती, भूतकालप्रयोगः सर्वं कर्तुं शक्नुमः। क्रियापदस्य किम् अस्ति तस्य उपसर्गः भवति, स्मृतवती विस्मृतवती, गतवती आगतवती, तस्मादेव गतवती आगतवती इति वयं वदामः। तत्र सर्वत्र वयं तत्र स्थापितुं शक्नुमः। प्रार्थयन्तः, गच्छतु आगच्छतु, स्मरतु विस्मरतु, प्लीज फॉरगेट इट, प्लीज रिमेंबर इट।
सर्वत्र तस्य उपयोगं भवति. If we just try to understand the order in which you are teaching, one is like an opposite. Upasarga adding one set is opposites, one is enhancing. What category? It is extending the same meaning with a greater scope. Because the Dhavana Kriyasya, Dhavana Kriya bhavati atra, Dhavanti eva. But it is adding some more scope of how are you running? You are following me and running. Etasya anyata na abhavat. Poshanam iti api vaktum shaknumat, parantu tadrishasya poshanam na, etasya extend karoti. Meaning kinchit scope extend karoti. Evame bhavati kila tatra. Atra pashyantu. This is the charm of Sanskrit. There are about 300 words out of gam dhatu etadrisham asmavi kartum shaknumah. Binna binna ritya. Sangachatvam samvadatvam iti vadamah. Sangachatvam is atra another form of this. You can make maybe 300 to 500 words with just gam dhatu, with all these 22 combinations you can make. It is the power of Sanskrit. Pashyantu. अत्र किंचित लघु केचन उदाहरण कानिचन उदाहरणानि एव अत्र स्थापितवान् अस्मि. गम धातु अस्ति गच्छति, आगच्छति, अवगच्छति. अवगच्छति मीन्स अंडरस्टूड, मीन्स इट गोस अप. अंडरस्टूड. अत्र पश्यन्तु, न केवलम् एक उपसर्गम्, उपसर्गद्वयम् उपसर्गत्रयमपि अस्माभिः उपयोगं कर्तुं शक्नुमः. अत्र प्र इति प्रति इति आहा इति उभयोपि यत्र स्थापितमस्ति. प्रति प्लस आ प्लस गच्छति प्रत्यागच्छति. So you don't have to use one upasarga, you can use multiple and get even different meanings. Pratyagachati means you come back to the same position. Pratyagachati, nearly agachati means coming. Pratyagachati means atra agatavan. Pratigachati means you went to the same place. Look at the power of upasarga. Atra pashyantu bhavantah. Prati उपसर्ग द्वयम् अस्ति अत्र. प्रति इति आ इति उभयोपि अत्र स्थापितम् अस्ति. प्रतिगच्छति एकमेव, प्रति एव. प्रतिगच्छति मीन्स वापस जाएगा इति हिंदी भाषायां वदन्ति किल. प्रतिगच्छति. निर्गच्छति लेफ्ट, लेफ्ट, ही लेफ्ट. ईच एक्सप्रेसेस डिफरेंटली. निर्गच्छति निर्गमनस्य समयः, टाइम टू गो. निर्गमनस्य समयः अभवत्, टाइम टू गो इति वदामः किल. तत्र निर्गमनम् इति वक्तव्यं. निर्गच्छति. संगच्छति वेंट वेल, सम्यक् अभवत्. संगच्छति. अपगच्छति, he went closer. He went away. Apagachati, he went away. Upagachati, he came closer. पश्यन्तु, तादृशस्य एक्सप्रेशन अत्र भवति इति पश्यन्तु. अप्रोप्रियेट पदस्य उपयोगं कर्तुं शक्नुमः. He came near, that's why संस्कृते अधिक पदस्य उपयोगं न आवश्यकम्. It's a very concise language, very powerful language. He came near me, सः अपगच्छति. He comes near me, सः अपगच्छति. Period. सर्वं तत्र अस्ति. क्षम्यताम्, उपगच्छति. सः दूरी गतवान्, अपगच्छति. अनुगच्छति. He follows him. यत्र सः गच्छति सः तस्य पुरतः गच्छति. अनुगच्छति, अनु follows. एवं 300 to 500 you can make out of just gum. क्रियापदस्य वैशिष्ट्यम् अत्र एव अस्ति इति अहं किञ्चित् प्रदर्शयितुम् इष्टवान्. Gum is the dhatu root. First day I said everything starts with a root and then some prefixes are added. No, the gum, after you add the ti is the prefix, suffix. The suffix is called ti. It's called ting. Once you add some rules, apply, and then the gum will become gach and then gachati. Kartari shap iti ekam asti, tasmad akara bhavati, evam rule asti. You can derive every word. Gum changes to the... Gum to gachati is an equation, step by step you can derive. Kartari shap iti ekam asti, tat agati atra akara bhavati. Evam one at a time the rule will kick. It's a simple logic. Software programming बहु लिखितम् अस्ति इदानीं. पाणिन्याः एतत् सूत्राणि सर्वं स्वीकृत्य बहवः साफ्ट्वेयर कृतवन्तः. तत्र भवन्तः स्थापयन्तु, तत् इक्वेशन कृत्वा कैलकुलेशन कृत्वा पदस्य विनियोगं करोति. संस्कृतस्य वैशिष्ट्यं तत्र अस्ति. Everything can be derived with an equation, step by step. In some cases, Anu may give
opposite meaning. Like it's a anupama. तत्तु अन्यत् नञ्च तत्पुरुष इति तत् अन्य तत् अनु उपसर्गः न उपसर्गः क्रियापदे एव भवति एकं सूत्रमस्ति तदर्थम् उपसर्गः क्रियापदे एव noun in noun you will not get upasarga that an is not na upama anupama it's called nanj tatpurusha samasa tattu anyat samasa किंचित वयं पश्यामः प्रति प्लस आ e plus a will become ya. There is a n sandhi. E plus a become ya. Prati plus a plus prati eka upasargah a dvitiya upasargah gacchati iti asti sarvam sandhyam pratyagachati bhavati. Again you can derive it. There are equations which you can use to derive it. Okay, when you say pratyagachati is every day you are here. Pratyagachati means he came back to the same place. Pa. Pratyagachati? He went back to Gach is going, Agach is coming. Astu, vayam idanim page 84 pashyama. तत्र वदम् इतः प्रारम्भं कुर्मः. अत्र प्रथम एवमस्ति. अत्र उपसर्गस्य उपयोगं कृत्वा वयं वाक्यं वदामः. तत्र उदाहरणं पश्यन्तु. छात्रः गृहं आ प्लस गम तस्मात् आगच्छति. आ इति उपसर्गः गम धातु अस्ति तस्मात् आगच्छति इति अभवत्. तादृशं वदन्तु. द्वितीयं नम नमति प्रणमति प्रणाम्स् इति वदामः किल. प्रणमति प्रणाम्स् इति कथम् अभवत्. प्र प्लस नम प्रणमति. भक्तः देवं प्रणमति. प्रत्यागच्छति. भूतकाले वक्तव्यं चेत् प्रत्यागतवान् किमपि वक्तुं शक्नुमः. प्रत्यागतवान् इति अत्र सर्वं वर्तमानकाले अस्ति. यदा यत् मया उक्तम् इट् केन् बि यूस्ड् वित् अदर् फार्म्स् आफ् द तस्मात् प्रत्यागतवान् अपि वक्तुं शक्नुमः भूतकालप्रयोगम् आवश्यकं चेत्. सहिति शत्रून् संहरति. ह्र धातु इज टू किल. ह्र दैट इज ह्र. संहरति. सैनिकाः संहरन्ति. उत्तमं. संहरन्ति बहुवचनम्. उत्तमं. प्रचि. परिपालयति. प्रोटेक्ट्स वेल पुत्रान्. अनन्तरं वस्त्रं प्रक्षालयति. प्रक्षालयति अस्ति किल. तत् क्षाल एंड प्रक्षालयति. गुरवः छात्रान् परिपृच्छति. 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 गुरवः तस्मात् परिपृच्छन्ति. परिपृच्छन्ति बहुवचनमस्ति. गुरवः इति गुरु इति पदस्य बहुवचनं. गुरवः एव पृच्छन्ति. कर्ता गुरवः तस्मात् बहुवचनं. क्रियापदमपि बहुवचने भवतु. भवान् वदतु चन्द्र. अधिवसति. अधिवसति. कवि काव्यं विल्लिखति. उल्लेखति. उल्लिखति इत्यादि अस्ति. उ अपि अस्ति. उल्लिखति अपि अस्ति. विल्लिखति. पोषणं विशिष्टेन लिखति इति विल्लिखति. ही राइट्स वेरी वेल.
उत्पतति jumps. See, patati is falling, ut is up. So utpatati is varam varam utpatati, jumping up and down. Upahasati. Sakim upahasati. Vismarati, vismritavan, vismritavati, vismaratu, vismarmarantu, sarvam. Forgot. अस्तु अत्र बालिके इति द्वौ वचनमस्ति. बालिकाः इति वयं चिन्तयामः, बहुवचने वयं वदामः. बालिकाः इति चिन्तयन्तु. बालिकाः गृह्णन्ति. बहुवचनं गृह्णन्ति. एकवचनं ते गृह्णाति, गृह्णन्ति, संगृह्णन्ति. अनन्तरं सृ धातोः सरति भवति. अनुसरति, अनुसारम् इति वदामः. अनुसरामः, सर्वं वक्तुं शक्नुमः. अनुसरति. कुत्र? सत्यं, मुद्रणदोषमस्ति. तत्र मुद्रणदोषमस्ति. निस्सरति. सृ प्लस् निस्, निस्सरति. अवतरति इति अर्थः. निस्सरति. उपकरोति. कृ धातु, कृ धातु करोति भवति. कृ तत्र धातुरूपस्य अपि किञ्चित् परिचयः भवतु इति. कृ धातोः करोति, उपकरोति. वृक्षः सर्वान् उपकरोति. इट् इस् हेल्पिङ्ग्, ऐ मीन् इट् इस् बेनिफिशियल् टु एव्रिवन्. अस्तु. करोति. उपसर्ग. So is it applied to the subject or object, the plural or singular? कर्ता. कर्ता बहवः सन्ति चेत् क्रियापदमपि बहवः भवति. अहम् अहं भवामि, वयं भवामः. वयम् इति कारणेन भवामः. अहं करोमि, वयं कुर्मः. कर्तायाः वचनं दृष्ट्वा क्रियापदस्य निर्णयं कुर्वन्तु. अस्तु, सपर्य किमपि वाक्यं वदतु. आपणस्य मध्ये स्तम्भः अस्ति. कापी कृतवती. एकः विद्युत्स्तम्भः अस्ति इति दिवाकरमहोदय उक्तवान्. भवतु. किञ्चित् बृहत् करणीयम्. अहं किञ्चित् बृहत् करिष्यामि. एकनिमिषम्. इदानीं पश्यन्तु. स्पष्टता भवति. व्यापारिणः क्रयविक्रयकार्यं कुर्वन्तः सन्ति. क्रयविक्रयकार्यं भवतु. बहूनि फलानि सन्ति. सुरभि आपणे किम् अस्ति? किञ्चित् स्पष्टतया पश्यन्तु भोः.
बहूनि फलं व्यापारं भवन्तः means you are telling you. ते बहूनि फलानि व्यापारं कुर्वन्ति. सस्य द्वितीय विभक्ति उपयोगं कृतवान्. व्यापारं कुर्वन्ति. किञ्चित् सः अपि उक्तवान्. जनः शाकां भवतु. सन्ति. उत्तमं. तस्मिन् मार्गे विक्रेताः विभिन्न प्रकारं फलं प्रदर्शयन्ति. प्रदर्शयन्ति. उत्तमं. विपणीं पृष्ठम् एकः वृक्षः अस्ति. कापीं करोति. पूर्वम् एतत् वाक्यमेव उक्तवन्तः. सेम् सेण्टेन्स् वास् टोल्ड्. भवतु. पुनरेकवारं प्रयत्नं करोतु. उत्तमं. फल आपणे पृष्ठतः विद्युत् यन्त्रं. सः उत्तमं. सः वदति फलापणस्य पृष्ठतः विद्युत् यन्त्रम् अस्ति. तस्मिन् विभागे कार्यं कृतवान्. तस्मात् तस्य दृष्टिः तादृशम् अस्ति. भवतु नाम. कुर्वन्ति करोति. एकः च कुर्वति, बहवः च कुर्वन्ति. अनन्तरम् अस्मिन् चित्रे आपणाः सन्ति. भिन्न भिन्न आपणाः सन्ति. तस्मिन् चित्रे अहम् अनेकान् जनान्. उत्तमं. पश्यन्तु, तत्र द्वितीयविभक्त्याः बहुवचनस्य प्रयोगं कृतवती सा. पश्यन्तु, तस्मिन् चित्रे अहम् अनेकान् जनान् पश्यामि. द्विवचनस्य द्वितीयविभक्त्याः बहुवचन प्रयोगम्. अनेकान्. रामान् अनेकान् इति. वदतु भोः. सरि. भवतु. कण्डोले उच्यतां भोः. सन्ति इति वदन्तु. स्तन सन्ति इति वदतु. कंडोले इनसाइड ओनली. सप्तमी. उत्तमं. द्वितीय चित्रं पश्यामः. एकं वदामः. योजितम् अस्ति. उत्तमं. वृक्षस्य पृष्ठतः एकं भवनम् अस्ति. तस्याः भवनम् इति अहं मन्ये. तस्मादेव सा वदति. भवतु. एकः मानवः शिरकवचे अस्ति. शिरकवचेन अस्ति. उत्तमं. हेल्मेट् कम्पल्सरि अभवत्. सः तत् निष्कास्य पुनरेकवारं न स्थापनीयम् इति तत्रैव भवतु इति. रात्रि निद्रामपि एवमेव करोति. शिरकवचेन एव निद्रां करोति अपि च. एकनिमिषम्. आपणे शाका अस्ति. अस्तु. एतत् पश्यन्तु भोः. सर्वस्य रुचिकरं भवति.
केवलं वाक्यत्रयम् अनन्तरं वयम् अग्रे गच्छामः वाक्यत्रयं वदन्तु शीघ्रेण वदतु क्रिकेट् क्रीडन्ति इति वदन्तु पर्याप्तं लघुबालकः रक्तवर्णकन्दुकं ताडेन दण्डेन प्रहृतवान् इति प्रथमकक्षायां मया उक्तं तत्र सत्यम् अभवत् I used an example, if you remember. I kept on changing. एकः लघुबालकः रक्तवर्णं कन्दुकं दण्डेन प्रहृतवान् इति एकं वाक्यं तत् सर्वम् अत्र अस्ति भवतु मार्गस्य मध्ये क्रीडन्ति उत्तमं तस्मिन् चित्रे चत्वारः बालकाः मार्गस्य मध्ये क्रीडन्ति उत्तमं वाक्यं भीतिं विना क्रीडन्ति विग्रहः इति वदतु अस्ति श्वेतवर्णविग्रहः इति वदतु भवतु विग्रहः इति भवतु अनन्तरं अस्तु वयम् अन्यत् विशेषप्रयोगं पश्यामः अनन्तरं समापयामः अन्यत् विशेषप्रयोगं वयं पश्यामः यदि तर्हि इफ् देन् यदि इफ् तर्हि देन् इफ् समथिंग देन् वदामः किल यदि अहं प्रतिदिनं संस्कृतस्य अभ्यासं न करोमि तर्हि सर्वं विस्मरामि उत्तमं वाक्यं किल यदि अहं प्रतिदिनं संस्कृतस्य अभ्यासं न करोमि तर्हि सर्वं विस्मरामि यदि तर्हि यदि अहं 8:30 कक्षां न समापयामि तर्हि श्वः आरभ्य कोऽपि न आगच्छन्ति सत्यं वा यदि तर्हि इति उपयोगं भवति एव यदि अहं समये न आगच्छामि तर्हि रैल्यानं न प्राप्नोमि परन्तु एकं जोक् मया वक्तव्यमस्ति एकः नागपुरतः देहलीं गन्तुं तस्य इच्छा आसीत् ग्राण्ड् ट्रङ्क् एक्स्प्रेस् अस्ति तेन द्वारा वयं गच्छामः इति चिन्तितवान् सः जागरूकतया कार्यं करोति तस्मात् अस्य प्रयाणदिनम् अद्य इति चिन्तयन्तु ह्यः एव सः स्टेशन् मास्टर् पुरतः गत्वा पृष्टवान् कदा रैल्यानम् आगच्छति इति सः उक्तवान् 2:30 आगच्छति 5 निमिषाणि एव अत्र स्थापयति अनन्तरं तद् गच्छति धन्यवादः इति उक्त्वा आगतवान् सो परैद्युः अद्य सः गच्छति प्लाट्फार्म् गच्छति 2:30 आगत्य 5:35 प्रतिगमनम् इति श्रुतं सः यदा अन्तर्गतवान् तत्तु 2:30 एकनिमिष ऊनः अभवत् 2:29 5:30 सः यदा प्लाट्फार्म् मध्ये गतवान् तत्र रेल्यानं वेगेन गच्छन् आसीत् सः पृष्टवान् अत्र कोऽपि आसीत् कः यानः इति सः पृष्टवान् एतत् ग्राण्ड् ट्रङ्क् एक्स्प्रेस् इति उक्तवन्तः सः महान् कुपितः सः साक्षात् तत्र स्टेशन् मास्टर् प्रकोष्ठं गतवान् किं भोः ह्यः अहम् आगतवान् भवान् 2:30 आगच्छति इति उक्तवान् अहं निमिषद्वय पूर्वमेव आगतवान् किम् एतत् सः उक्तवान् एतत् ह्यस्तन रेल्यानम् अद्यतन रेल्यानं श्वः आगच्छति इति उक्तवान् भवतु यदि श्वः विरामः अस्ति तर्हि रमा निश्चयेन भवतः गृहम् आगच्छति नो चेत् सा कार्यमग्ना कार्यालयं गच्छति चेत् अन्यस्य गृहं गन्तुम् अवकाशः न लभ्यते विरामः अस्ति चेत् आगच्छति वदन्तु यदि तर्हि वाक्यद्वयं वदन्तु यदि तर्हि
श्लोकस्य अर्थ्यम् अवगच्छति. वेरी गुड, उत्तमम्. मोक्षं न प्राप्यते. मोक्षस्य सुलभः मार्गः प्राप्तः इदानीं. कार्यस्य विषये न भोः, मोक्षस्य मार्गः तु अन्य. प्रमोशन् न प्राप्नोमि इति वदतु, तत्तु उत्तमं. नो चेत् IIM-तः बहिर्गच्छामि इति वदतु, तदपि उत्तमम्. उत्तमं वाक्यं. वाक्यं तु उत्तमम्. उत्तमं वाक्यं. यदि तर्हि आगच्छति वेट् भवामि, अनन्तरं पश्यामः. वेट् भवामि इति वदतु, वाक्यं तु सत्यमेव. अनन्तरम् अन्यत् नूतन प्रयोगः वयं पश्यामः, तदपि उपयोगाय भवति. पश्यन्तु, आरभ्य पर्यन्तं, फ्रम् टु काश्मीर आरभ्य कन्याकुमारी पर्यन्तं भारतदेशः अस्ति. काश्मीर आरभ्य कन्याकुमारी पर्यन्तं भारतदेशः अस्ति. अद्य प्रातःकाल आरभ्य 6:30 पर्यन्तम् अहं संस्कृतमेव पठितवान्. आरभ्य पर्यन्तं. भवान् आरभ्य भवती पर्यन्तम् उत्तमवाक्यानि वदन्तु. प्रत्येकम् उत्तमवाक्यानि वदन्तु. आरभ्य पर्यन्तम् इति प्रयोगस्य आवश्यकता भवति एव. फ्रम् टु, इतः आरभ्य ततः पर्यन्तम् इति वक्तुं वयं शक्नुमः. पश्यन्तु, अत्र अद्य आरभ्य बुधवासरः पर्यन्तं विरामः अस्ति. 2-3 days हालिडेस् अस्ति चेत् वयं वदामः किल, अद्य आरभ्य बुधवासरपर्यन्तं विरामः अस्ति. दिनत्रयं दिनचतुष्टयं भवतु. एवं भवान् आरभ्य भवती पर्यन्तम् एकम् उत्तमं वाक्यं वदन्तु. अत्र आरभ्य पर्यन्तम्, आरभ्य इति अस्ति किल, तस्य तः इति अपि उपयोगं कर्तुं पञ्चमी भवति. अनन्तरम् अहं वदामि, आरभ्य इति अस्मिन् स्थाने तः अपि वक्तुं शक्नुमः. तः इति कन्याकुमारीतः चेन्नै पर्यन्तं तमिळ्नाडु प्रदेशः अस्ति. आरभ्य पर्यन्तम्, आरभ्य इति पदस्य तः अपि वक्तुं शक्नुमः. कन्याकुमारीतः चेन्नै पर्यन्तं तमिळ्नाडु प्रदेशः अस्ति. अद्य प्रातःकालतः फ्रम् टु, फ्रम् पर्यन्तम् इस् अप् टु or till or whatever. उभौ समानम्. आरभ्यः पर्यन्तमपि वक्तुं शक्नुमः, तः पर्यन्तमपि वक्तुं शक्नुमः इत्येव अहं वक्तुम् इच्छामि. नैव तादृशं न. आरभ्यः इति पदस्य स्थाने तः अपि समानम्. एतस्य परिवर्तयन्ति चेत् अर्थम् अन्यथा भवति किल. न पश्यन्तु, अत्र अद्य पर्यन्तं बुधवासर आरभ्य तदपि कर्तुं शक्नुमः. मीनिङ्ग् हाव् टु चेञ्ज्, बट् वाक्यम् अशुद्धं न. तस्य प्रश्नः एषः आसीत्, एतस्य वयं परिवर्तनं कर्तुं शक्नुमः वा इति. यदि भवन्तः परिवर्तयन्ति, वाक्यस्य अशुद्धता नास्ति, अर्थस्य अपि परिवर्तनं भवति. तावदेव. वाक्यस्य अशुद्धता न, अर्थस्य परिवर्तनं भवति. किमर्थम् इत्युक्ते फ्रम् टु इफ् यु चेञ्ज् इट् विल् चेञ्ज्. तावदेव. तः पर्यन्तं न उभौपि कुर्वन्ति. तः सुलभाय भवति इति उभौपि कर्तुं शक्नुमः. आरभ्य पर्यन्तमपि तः पर्यन्तमपि. तः सुलभतया अस्ति इति तः इति वयम् उपयोगं कुर्मः. पञ्चमी विभक्ति तः भवति, तस्मात् एव तः इति वयं कुर्मः. हिमालय पर्वत आरभ्य विंध्या पर्वत पर्यन्तो आर्यावर्त प्रदेश अस्ति. उत्तमं वाक्यं कर्तुं शक्नुमः.
तस्य आरभ्यस्य पर्यन्तं तस्य न परिवर्तनं करोतु, मध्ये यत्किमपि कुर्वन्तु, चिन्ता न, अर्थस्य अन्यथा न भवति। किमपि वदन्ति आरभ्य पर्यन्तं? सर्वे जनाः आरभ्य रात्रि पर्यन्तं करवाणि भाषणं उत्तमं वाक्यं। सर्वे जनाः प्रातःकाल आरभ्य रात्रिपर्यन्तं करवाणीं स्वीकृत्य भाषयन्तः सन्ति। एवं उत्तमं वाक्यं वदन्तु भोः। उत्तमं वाक्यम्। अस्मिन् कक्षायां we say there are people from age of 6 to 60. उत्तमं वाक्यं। So प्रातःकाले नववन्दनम् आरभ्य सायङ्काले पञ्चवन्दनं पर्यन्तं पश्यन्तु भोः, प्रातःकाले 9 आरभ्य सायङ्काले 5 पर्यन्तं मम विद्यालयः अस्ति। But I will tell a nice joke in English and stop. Somebody asked me when does school work? So the answer was, my school works from 5 to 10 to 10 to 5. Lunch break is 2 to 2 to 2 to 2. अस्तु, वयं श्वः मिलामः। श्वः न, श्वः अहं देहलीं गच्छन् अस्मि, तस्मात् श्वः विरामः संस्कृतकक्षार्थं। परश्वः वयं मिलामः। श्वः कक्षा नास्ति। श्वः कक्षा नास्ति इति कारणेन अद्य 6 दिनानि अभवत्, 5 दिनानि अभवत् वा? 6 दिनानि अभवत्। तस्मात् परश्वः यदा भवन्तः आगच्छत्यः तदा एकस्मिन् पेपर् मध्ये गत मासे वा गत सप्ताहे किम् अभवत् इति 6 वाक्यानि, आगामि सप्ताहे अथवा आगामि मासे किं करिष्यन्ति इति 6 वाक्यानि लिखित्वा अर्पयन्तु। अहं करेक्शन् करोमि। होमवर्क। Tomorrow is holiday, so you have to do some work. 6 sentences about last week or last month, 6 sentences about next week or next month. यत्किमपि विषयं स्वीकृत्य होमवर्क करणीयं। प्रति एकस्य कृपया पेपर् मध्ये लिखित्वा स्थापयन्तु। शुभरात्रि।